Namaste devotees. In this video, let's listen to a very rare as well as powerful mantra. This mantra is named as Mrutyunjaya Mantra. By listening to this powerful mantra, fear of death will be removed. Lord Shiva will give protection to the devotees and Pitru Dosha will also be removed. Not only this, happiness and prosperity will also be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Mrutyunjayaya Namaha. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. Anathah Paramanandam Kaivalyah Padagaminam Namami Shirasa Devam Kim no Mrityuh Karishyati. अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं। कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं। कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं। कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।